सत्यनारायणव्रतकथायां प्रथमोऽध्यायं वनमाले विदेशाङ्गे शृङ्गेरक्रीडनन्दके श्रीमान् नारायणो विष्णुर्वासुदेवो ह्यरक्षतु वनमाले विदेशाङ्गे शृङ्गे चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवो ह्यरक्षतु श्री वासुदेवो ह्यरक्षतो नम इति द्वितीयोऽध्यायः। सूतोवाच अथान्यस्मरवक्ष्यामि कृतं तेरवाद्यं यश्चिदकाशैवरम्ये ह्यासेविप्रोति निर्धरः क्षत्रभ्यां व्याकुलो भूत्वा नित्यं बभ्रामभूतले दक्षं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मणप्रियः वृद्धब्राह्मणप्रत्यमादरादं किमर्थं प्रमदे विप्रभैरत्यं सुदुःखितः तत्सर्वं शोधमिच्छामि कक्षदान् ब्राह्मण उवाच रावणोदयद्रोहं भिक्षार्थं वैभ्रमे महीम् उवाचमधिजानासे कृपया कथय प्रभो वृद्धब्राह्मण उवाच सत्यनारायणविष्णुर्वाञ्छितार्थप्रदः फलप्रदः तस्य त्वं भोजविप्रः कुरुष्व प्रथमोत्तमं यत्कृत्वा सर्वदिक्खेभ्यो मुक्तो भवति मानवः ध्यानञ्चवदस्य प्रायाभाष्येत्तदं सत्यनारायणविद्धस्तत्रैवान् दृढधीयतं तद्वृतं सङ्गरिष्यामि यदुक्तं रावणेन मे इति सञ्जितप्रवदरात्रौरित्रान्नलब्धवान् तदप्रादमद्धाय सत्यनारायणं हर्षसङ्कल्प्याक्षार्थमगवद्विजः तस्मै दिने विप्रहं प्रचुरं द्रव्यमप्तवान् तेनैव बन्धुविस्तारं दत्तस्य प्रथमाचरणं सर्वदुःखविनिर्मुक्तः सर्वसम्पत्समन्वितः बहुवश्रेष्ठव्रतस्यास्प्रभावदः त्वप्रतिकाले च मासि व्रतं कृतम् एवं नारायणस्य व्रतोत्तमः सर्वपापविमुक्तो दुर्लभं मोक्षमप्तवान् व्रतमस्य विप्रपृथिव्यां सङ्गर्षते तदैव सर्वदुःखं च मनुजस्य विनश्यते। सूत उवाच एवं नारायणेनोक्तं नारदाय महात्मने मया दत्तविप्राः किमन्यत्कथया विवहं ऋषय ऊचुः तस्मात् विप्राचितं केन पृथिव्यां चरितं मने तत्सर्वं शोधविद्यामहर्तास्माकं प्रजायते। सूत उवाच शृणध्वं मनयः सर्वे वृतं तेन विभवविस्तरैः बन्धुभिः स्वजनैः सार्धं कृतमुद्यतः एतदनन्तरे काले काष्ठक्रियेता समागमते बहिकाष्ठं स्थाप्य विप्रस्य गृहमादयौ कृष्णया पीडितात्मा दृष्ट्वा विघ्नकृतं वृतं प्रणमद्लं राहत्यवदं क्रियते त्वयं कृते किं फलमाप्नोति विस्तरात् वद मे प्रभुं विप्रोवाच सत्यनारायणस्येदं व्रतं सर्वेक्षितप्रदं तस्य प्रदादान्ये सर्वं धनधान्याधिकं महलं तस्मादेतद्व्रतं ज्ञात्वा काष्ठक्रीत्वा विहर्षितः भगवजलप्रसादं च भुक्त्वा स नगरं त्यजौ सत्यनारायणं देवं मनसा चेत्यजन्त्यजल काष्ठविक्रीतो ग्रामे प्राप्यते ताद्ययद्धनं तेनैव सदैवस्य करिष्ये व्रतमत्तमम् इति सञ्चित्य मनसा काष्ठं दत्त्वा मस्तके जगामनगररम्यं धनिनां यत्र संस्थितिः तद्दिने काष्ठमूलत्यत्रणं प्राप्तवानसौ ततः प्रसन्नहृदस्वत्पुङ्गदले फलं शर्करां घृतदुग्धेजं गोधूमस्य चूर्णकं कृत्वैकत्रसपादञ्चं गृहीत्वा स्वगृहं त्यजौ ततो बन्धून् समाहूय चकारविधिनामृतं तद्व्रतस्य प्रभावेन धनत्रान्वितो भवतं ह्यलोके सुखं भुक्त्वा चान्ते सत्यपुरं त्यजौ इति श्रीस्कान्दवर्णदेवाखण्डे श्रीसत्यनारायणव्रतकथायां द्वितीयोऽध्यायः। कृष्णार्पणमस्तु सर्वं कृष्णार्पणमस्तु विष्णवे नमः विष्णवे नमः विष्णवे नमः। श्रीलक्ष्मी सत्यनारायणदेवर दिव्यपादारविन्दके गोविन्द हरि गोविन्द गोविन्द। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजप्रजे। ॐ अतसे पुष्पसङ्काशं पीतवासमर्पितं ये नमस्यन्ति गोविन्दं न तेषां विद्यते भयं न तेषां विद्यते भयं विष्णवे नमः। अथ तृतीयोऽध्यायो उवाच
पररक्रे प्रवक्ष्यामि षड्वं निदत्तमाहं पुरादोल्क मुखो नाम निर्वस्यासेन्महे मदहं जितेन्द्रियहं सत्यवादी एव देवालयं प्रति दिने दिने धनं दत्त्वा जान् सन्तोषेण सुदेहं भार्या तस्य प्रबुद्धादा सरोजवदना सुदे भद्रशीलार्थे तीरसत्यस्य व्रतमाचरतम् एतन्नन्तरधातुरेक समागतः वाणिज्यार्थं बहुधनैरनैकं परिपूजितः नावं संस्थाप्य तेरे जगाम तिरुपतिं प्रति दृष्ट्वा विदनं भूमं प्रत्यकल्यान्वितः साधुरुवाच किमिदं कुरुषे राजन् भक्तियुक्तेन चेतसा प्रकाशं कृतस्त्रं शोधमिच्छामिदं प्रदं राजोवाच पूजनं क्रियते साधो विष्णोरतुलतेजसः प्रदं च स्वजनैः सार्धं पुत्राद्या भक्तिकां निजं गोपस्य वचनं श्रुत्वा साधुप्रोवाच सादरं सर्वं कथय मे राजन् करिष्येऽहं त्वयोदितं ममापि सन्ततिर्नास्ति ये तस्मज्जायते ध्रुवं तव निवृत्तिवाण्या सानन्दोत्तमागतः भार्यायै कथितं सर्वं रतं सन्ततिदायकं तदा पश्यामि सदा मे सन्ततिर्भवेदम् इति लीलावतीं प्राहं पत्नीं साधुत्वम् एकस्मिन् दिवसे तस्य भार्या लीलावती भर्तृयुक्तान् दत्त भवद्धर्मपरायणं गर्भिणी तस्य भार्या सुप्रदादतः दशमे मासि वै तस्याः कन्या रत्नमर्यादितं दिने दिने सवृते शुक्लक्षेदाश्रे ततो वणे कन्यकाया जातकर्मसमाचरतं नाम्ना कलावती तन्नामकरणं कृतं ततो लीलावती प्राह स्वामिनं मधुरमजहं न करोषि किमर्थं वै परासङ्कल्पितव्रतं साधुरोवाच विवाह समये तस्या करिष्याम्यतं प्रियम् इति भार्यां समाश्वास्य जगामनगरं कृतं लीलावती कन्या ववृधे पितृवैष्णवीं दृष्ट्वा कन्यां ततस्तान्नगरे स्थितवत्सहं मन्त्रित्वा तदं दौरं प्रेषयामास धर्मविदं विवाहार्थं च कन्यादिप्रंशेष्वजारजं तेनाद्यब्दस्य दोदौ काञ्चनं दहिरं तयोः तस्मादेवं समादाय कतुहितं दृष्ट्वा सुन्दरं बालं वणिक्पुत्रं गुणान्वितं ज्ञाधुर्बन्धस्यादिप्रतिष्ठैरदेशं दत्तवान् साधुराहूया कन्यां तस्मै विधानतम् ततो भार्यवशात्तेन विस्मृतं व्रतमत्तमं विवाहसमये तस्यास्ते नष्टभवत्प्रभवं तत्कालेन नियतो निजगृहविशारदः वाणिज्याभिषेकं जामातु सहितो वणिकम् रत्नधारवैरम्ये गत्वा सिन्धुसमीपतः वाणिज्यमग्रौ साधुजामातु श्रीमतः सह तौ गतौ नगरे रम्ये चन्द्रकेतोर्वस्तजम् एतन्नेव काले लुब्धनारायणप्रभुं भ्रष्टप्रतिज्ञमालोक्य शापं तस्मै प्रदत्तवान् दारुणं कठिनं च अस्य महदर्थं न विषयम् एकस्मिन् दिवसे राज्ञो धर्मादाय स्फुरः तत्रैव च गतश्चोरो वणिजौ यत्र संस्थितौ तत्पश्चात् धावकान् दूतान् दृष्ट्वा भीमेरचेततं धनं संस्थाप्य तत्रैव सदृशेखरमलक्षतः ततो दूता समायात्रास्ते वणिकं दृष्ट्वा दुर्धनं प्राप्तवानिदमणिस्वं हर्षेण भावमानाश्च गोचरसमीपतः तस्करवद्भवदमानेदवरुध्याज्ञावदं प्रभो राज्ञाज्ञहं तादृशैर्भवत्तादुदावों स्थावजामास्वदेवाशं कारागारे अविचारतः सुतोवाचं मायया सदेवस्य नश्वदं जलयोरजः अतस्तयोर्धनं राज्ञा गृहीतं चित्रकेतुना तस्यावादवर्गेः भार्यादेवादुच्यतं चोरेणापहरणं सर्वं भेत्यस्तुनन्दनम् आधिव्यादिसमायुक्ताक्षप्य पासादुच्यतम् अन्ननिन्दा प्राभुत्वभ्रां गृहे गृहं कलावतीतु कन्यावे पुत्रामृतवासुरम् एकस्मिन् दिवसे जादाशुधार्ताद्विमन्दिरं गत्वा पश्यतु व्रतं तत्र सत्यनारायणस्थितम् उपविश्य कथां शत्रुं प्रार्थयवत्यवे प्रसादवक्षणं गत्वा एवरात्रगृहं प्रति माता कलावतीं कन्यां कथयामास प्रेमतः पुत्री अरात्रौ स्थिता कुत्रगिन्दे वर्तते कन्या कलावती प्राहं मातरं प्रति सत्वरं या देवतमाश्वान् चेतस्यत्यजं तच्छ्रुत्वा कन्यकावाक्यं व्रतं कर्तुं समत्यतं तवदादुणिक्भार्या सत्यनारायणस्थितं व्रतं जगदाभ्ये बन्धुविस्मजनैः सह भर्तृजामाधरुक्षिप्र मागच्छेतां स्वमाश्रयम् अवराधं च मे भर्तृजामाधन्तु मर्हसि इति दिव्यं परवरे सत्यदेव पुनः
प्रतीरानेन दुष्टोद्यनारायणप्रहं दर्शयामास पत्नी चन्द्रकेलं प्रभोक्तमं बन्धनं मोचय प्रादर्वणयमुत्तमं देयधनं सर्वं गृहीतमत्वयागुणं नो च त्वां नाशयिष्यामि सराधनमुद्रकम् एवमाभाष्यराजानं ख्यानगम्यो भवत्प्रभवं ततः प्रभातते राजा तस्पजनैः सह उपविश्य सभामध्ये ब्राह्मणजनं प्रदे बद्धौहाजभिषेकमोदित्वणैः सदाौ इतिरात्नो शिल्पमुदित्वमहाजनौ समानीय नमस्याग्रे प्राहुस्तेविनागतः आनिदत्वमणिपुत्रौ मुक्तौ निगडबन्धनात् ततो महाजनत्वा चन्द्रकेतं प्रवोत्तमं स्मरन्तौ पूर्ववृत्तान्तं निर्वृत्तलं राजावणिस्तुक्षवयं प्रोवाचसादरम् दैवात् प्राप्तं महत्तुक्यमिदानीं न स्वैवयं तदा निकटसन्ध्यागं क्षौर कर्माभ्यः कारयितं वस्त्र अलङ्कारं दत्त्वरिदष्टवस्त्रं पुरस्कृत्यमणिपुत्रवशात् दोषयद्भुजं पुराणेतं तु तद्रव्यं द्विगुणीकृत्यत्वान् प्रोवाचदुवत्तो राजा गच्छदादोजाश्रयं राजानं प्रणत्याः गन्तव्यन्त्वत्प्रसादतः इति श्रीस्कान्ददेवाखण्डे श्रीसत्यनारायणकृतकथायां द्वितीयोऽध्यायं श्रीकृष्णार्पणमस्तु सर्वं कृष्णार्पणमस्तु विष्णवे नमः विष्णवे नमः विष्णवे नमः श्रीसत्यनारायणदेवर पादारविन्दके गोविन्द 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 विश्वेश्वरवदं देवं जगदप्रभवाप्यजं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं वासना वासुदेवस्य वासितन्ते भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्री वासुदेव नमोऽस्तुते ॐ नम इति ऋतगं सत्यं परब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेखं निरूपाक्षं विश्वरूपायते नमः विश्वरूपायते नमः ॐ सुदत्तोऽध्यागुरुवाच यत्रानुगतवान् साधर्मङ्गलाय पूर्वकां रावणाय दत्त्वाददातनगरं यत्तोरे गते साधौ सत्यनारायणप्रभुं प्रज्ञासङ्गतवान् साधुमस्तवनं स्थितं ततो महादत्तहेलयास्य देवतं पृच्छते वदन्मित्रान्नेतं किमच्यते यदा प्राजगं देव व्रजते तृणं मम निष्ठुरञ्च वयं मृत्वा दत्तं भवदेवजहम् एवं प्रागश्रीरं दण्डे तस्यतमेव दहं यत्तोरं ततो गत्वा स्थितसिन्धुसमीपतः गते दण्डे साधुश्चाकृतनत्यग्रस्तम् उद्भिदां तरणं दृष्ट्वा विस्मयं परमम् एव पुष्पारदादिकं देवमोक्षदवनवृत्पवे लब्धधन्यवणिपुत्रश्चतश्चिन्तान्वितो भवतं तदा दुहितो कान्तो भजनं चेदपप्रवेदं किमर्थं क्रियते शोकः शापो दत्तश्च दण्डिनं शक्यते तेन सर्वमहि कर्तुं च तरणंशयः अतश्चरणो यामो वाञ्छितायुविश्वयं या मातृवचनत्वास्काशङ्गतस्तुतं दृष्ट्वा च दण्डिनं नत्वा प्रोवाच सादरं क्षमस्पदाराधने दत्तं तदन्यथो एवं भ्रमरत्वा महाशोकाकुलो भवतं प्रोवाच वचनं दण्डे विलवन्तं विलोक्यजम् आरोधिषवद्वाक्यं मम पूजा बहिर्मुखः ममाज्ञया चतुर्बुद्धे लब्धं दक्कमहुर्मुहुहं तत्कृत्वा भगवद्वाक्यमस्थितं कर्तुमुच्यतः साधुरोवाच तन्माद मोहिताः सर्वे ब्रह्माद्यास्त्रिदिवौकसं न जानन्ति गुणारूपं तवाश्चर्यं प्रभो मूढोऽहं त्वां कथं जाने मोहितस्तवमादिजं प्रसीदभूयिष्यामिदाभिस्तरेः देहवित्तं ततः सर्वं रक्ष मां शरणागतं श्रुत्वा भक्तितं मातृप्रदिष्टो जनार्दनः वरं च वाङ्ख्यं दत्त्वा तत्रैवान्तरदधे हरिः ततो नावं समारुह्य दृष्ट्वा मित्रप्रभवितं कृपया सर्वस्य बलं वाञ्छितं मम यद्यत्वा स्वजनैः साधं पूजां कृत्वा यथाविधे हर्षेण च भवत्पूर्णः ते प्रसादतः साधुर्यमात्रं प्राह पश्यतं मम दूतं च प्रेषयामास निर्वृत्तस्य शोचकं
दोदोदं नगरं गत्वा साधु भार्यां विलोक्य च निकटे नगरस्थिवा रामात्मसहितोपणिकिम् आगतो बन्धवर्गैश्च वत्तैश्च बहु हिरण्युतः क्षत्वादोदमुखवत्त्वात्महर्षवते सतिं सत्यपूजां कुरुष्वेति प्रोवाच तनुजां प्रतिं प्रजां शीघ्रमागत्य साधु सन्दर्शनादिजम् इति मातृव्रतसमाप्तिजम् प्रसादं च प्रत्यज्य गता सर्वतं प्रतिं तेनष्टदेवो भट्टारं तरणिं तदा क्लावदे कन्यानविलोक्यजम्पतिं शोकेन महदात्र रुदती च पदत्फलें बीजेन प्रसास्ताधुक्यमास्त्रिवदभ्यवोदं चिन्तयन्तस्य दैर्वस्त्रिवाहकाः ततो लीलावती कन्यां पुष्पास विह्वला भवतं विलला पादख्ये वृद्धान्तेदुप्रवेदम् इदानीं नौ तया साधं कथं सुबोधलक्षितः न जाने कस्य हेलयाति विरहजं सत्यदेवस्य महात्म्यं ज्ञातुमत्र शक्यते यद्युक्त्वा विलला तया संस्कृतैः सह ततो लीलावती कन्यां क्रोडे कृत्वा रोदहं कलावती कन्यां स्वावृक्षितं गृहीत्वा वादुके स्त्यानुगन्तं च मनोदतिं कन्यायाश्चलं स्वारसञ्जनोमणिकम् अतिशोकेन सन्तप्तिर्मयामास परमगतं हृदं मा सत्यदेवेन भ्रान्तोऽहं सत्यमादिजं सत्यभोजां करिष्यामि पुरस्तरे इति सर्वान् समाहूय कृतिर्मनोरथं नत्वा दण्डवत् भूमौ सत्यदेव पुनः परं ततस्तदेवो दीनानां परिपालकः जगादवजनं यम्ने कृपयावत्रस्थलं त्यक्त्वा वृदान्ते कन्या पतिं दृष्टमागतम् अतो दृष्टभवत्तस्य कन्यकाया पतिरुत्सवं गृहं गत्वा वृदान्ते भक्त्वा सादाचिदित्तनं लब्धभर्तृ सुधा साधो भविष्यति निसंशयः कन्यकादादृशं कृत्वा केनमण्डलादं क्षिप्रं तदा गृहं गत्वा प्रसादं जपवोजसं सा पश्चात् पुनरागत्य स्वदम्पतिं क्लावती कन्या च कादृशं प्रतिम् इदानीं च गृहं याः विलम्बं कुरुषे कथम् तच्छ्रुत्वा कन्यकावाक्यं सन्तुष्टो निसुतः पूजनं सदैवस्य कृत्वा तत्र विधानतः वरे बन्धुगणेदानं जगामि मन्दिरं पौर्णमास्याञ्च सङ्क्रान्तौ कृतवान् सत्यभोजनं यलोके सुखं गत्वा चान्ते सत्यपुरं तिलवम् इति श्रीस्कान्दवर्णदेवाखण्डं श्रीसत्यनारायणव्रतकथायां चतुर्थोऽध्यायं पूर्णं हरिकृष्णार्पणमस्तु सर्वं कृष्णार्पणमस्तु विष्णवे नमः विष्णवे नमः विष्णवे नमः श्रीसत्यनारायणदेव पादारविन्दके गोविन्द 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 आदौ देवकी देवी गर्भजननं गोपी गृहे वर्धनं मायापूतनि जीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदन औरवादिहरणं कुन्तीजसत्पालनं श्रीरत्थागवतं पुराणकथितं श्रीकृष्णलीलामृतं कृष्णं नारायणं दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे सदासुतं हरे कृष्ण शङ्खचक्रगदाधरं सर्वदा सर्वदोऽयं गुरुमाधव रक्षणं कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय श्रीगोविन्दाय नमो नमः हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे पंचमोऽध्यायः स्थूलभूवादम् अदानस्मरक्षामि श्रुत्वनित्तमाः आसीदं गद्भजपुराद प्रजापालकपरहं तथादेवस्य वार्तमावदहम् एकदास्मिन् गत्वा बहुविधान् पशून् आगत्य प्रभवञ्चाश्वभोजनं गोवा कुर्वन्ति सन्तुष्टावक्तियुक्तसबान्धवाः राजा दृष्ट्वा दर्पेण न गत्वन्नाम सहं ततो गोपगणास्त्वे प्रसादं गृहन्निधवं संस्थाप्य पुनरागत्य उत्पादवेदहेत्सदं प्रसादं सन्दध्य राजा दुःखमवावदः तस्य पुत्रशतं नष्टं धनधान्यादिकं चेदं सत्यदेवेन तस्तिरं नाशितं मम निश्चितं
अतस्त्रैव गच्छामि यत्र देवस्य पूजनं मनसा विनिश्चित्येव गोपालसन्निधौ ततो देवस्य पूजां गोपगणेशः भक्तिश्रद्धान्वितो भूत्वा चकारुधिरान्द्रवः सत्यदेवदादेन धर्मत्रान्वितो गतम् इहलोके सुखं भक्त्वा शान्ते सत्यपुरं व्रजेत् सत्यशान्ते सत्यवरं दिलो सूतोवाच य इदं कुरुते सत्यव्रतं परमदुर्लभं शृणोति कथां पुण्यां भक्तियुक्तफलप्रदां धनधान्याधिकन्दस्य भवेदस्य व्रतादतः दरिद्रो लभते वित्तं बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत सत्यमेव न संशयः ईप्सितं च फलं भक्त्वा चान्ते सत्यपरं व्रजेत् सूतोवाच इति वा कथितवक्त्रा सत्यनारायणं यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः विशेषतः कलियुगे सत्यपूजा फलप्रदं केचित् कालवश्यन्ते सत्यमेशं तमेव च सत्यनारायणं केचिदं सत्यदैवं तथा वरं नानारूपधरूपत्वं सर्वेषाम् ईप्सितप्रदः भविष्यति कलौ सत्यव्रतरूपी सनातनः य इदं पठते नित्यं शृणोति मुनिसत्तमाः सत्यं नश्यन्ति पापानि सत्यदेवप्रसादतः सत्यं नश्यन्ति पापानि सत्यदेवप्रसादद्वेष्टिस्कान्दुरेव कण्डश्रे सत्यनारायणव्रतकथानां सम्पूर्णं हरिश्रीकृष्णार्पणमस्तु सर्वं कृष्णार्पणमस्तु विष्णवे नमः विष्णवे नमः विष्णवे नमः श्री सत्यनारायण देवर दिव्य पादारविन्दके गोविंद नि गोविंद गोविंद मंगल ओम मंगलनीराजनं समर्पयामि ओम यो वेदास्त्र प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिरेनस्त्यं यः परस्य महेश्वरः नमोऽस्तनन्दानं सहस्रमूर्तयं सहस्रपादाक्षरोर्वाहवं सहस्रनाम्ने पुरुषादशाश्वतं सहस्रकोटि नमो ब्रह्मण्यदेवाय गो ब्राह्मण हिताय च जगद्धिराय प्रस्ताय काम्यार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ते प्रदक्षिणपदे पदे पापोऽहं पाप शरणागतवत्सलम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष पुरुषोत्तमम् ॐ सत्यनारायणं देवं वन्देऽहं कामदं प्रभं लीलया कृतं विश्वं येन तस्मै नमो नमः विद्या बुद्धि धनैश्वर्यवत्रोत्रासम्पदः साक्षं नरसिंहं दैत्यसोदरं ऋषिकेशं जगन्नाथं वागीशवरदायकं गुणत्रयं गुणातीतं गोविन्दं गरुडध्वजं जनार्दनं जनातीतं जानकीवल्लभं हरं प्रणमामि सदा भक्त्या नारायणपदं परं दुर्गमे विषमे घोरं शत्रुभिः परिपीडिते विस्तारे सर्वेषु तदा निश्रवयेषु च
नामान्येतानि संकीर्त्यम् ईप्सितं फलमाप्नुयात् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं नमाम्यहं ध्याये सत्यं गुणातीतं गुणत्रयसमन्वितं लोकनाथं त्रिलोकेशं कौस्तुभावरणं हरिं नीलवर्णं पीतवस्त्रं श्रीवत्सवदभूषितं गोविन्दं गोकुलानन्दं ब्रह्माद्यैरपि पूजितं गोविन्दं गोकुलानन्दं ब्रह्माद्यैरपि पूजितं श्रीलक्ष्मी सत्यनारायण स्वामिने नमः प्रसन्नकाले प्रार्थनां करिष्ये पुनरेकादेवയുടെ പ്രാർത്ഥന സത്യനാരായണ പൂജ ഫലപ്രദാനം यद्गत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः सर्वदुःखेभ्यो निपत्तर ಈ ವ್ರತಮಂತಿನಳಿಗೆ ಸಮಸ್ತ ನಮ್ಮ ದುಃಖನ ಪೂರ ದೂರ ಮಂತ್ರಿಗೆ ಸರ್ವ ಪಾಪಗಳ ಮುಕ್ತೋ ದುರ್ಲಭಂ ಮೋಕ್ಷಮಪ್ತವಾನಂದನೆಯದಾದ ಈ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ಆರಾಧನೆ ಮಂತ್ರಿನಿಗೆ ಸಮಸ್ತ ನಮ್ಮ ಜನ್ಮ ಜನ್ಮಾಂತರದ ಪಾಪಗಳ ಬೇಕಾದ್ರೆ ಪಾಪಾಪಹಾರಿ ಎಂದರೆ ಇದ್ದಾರೆ ಸಮಸ್ತ ನಮ್ಮ ಪಾಪ ಆರ್ನಿಗೆ ಸಮಸ್ತ ನಮ್ಮ ಪಾಪ ಪುರುಷರು ದುರ್ಲಭಂ ಮೋಕ್ಷಮಾಪ್ತವಾನಂದ ಮೋಕ್ಷ ಪಡ್ತಾನ ದುರ್ಲಭ ಅಂತ ಮಾದರಿಗಳಾಗುತ್ತೆ ವಸ್ತುತ್ವ ಅಂಜನ ಮೋಕ್ಷದ ಪ್ರಾಪ್ತಿ ಅನ್ನೋದು ಬಂದಿರ್ಚನೆ ಈ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿನ ಆರಾಧನೆ ಮಂತ್ರಿಗಳಿಗೆ ದುಃಖ ಶೋಕಾದಿ ಶಮನಂ ಧನ ಧಾನ್ಯ ಪ್ರವರ್ಧನಂ ಸೌಭಾಗ್ಯ ಸಂತತಿಕರಂ ಸರ್ವತ್ರ ವಿಜಯ ಪ್ರದಮದ ಈ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿನ ಆರಾಧನೆ ಪ್ರಥಮಂತಿನಡೆಗೆ ನಾನಾ ರೀತಿಯಾದ ನಮ್ಮ ಪಾಲುವರ್ತಿ ಮಾತು ನಮ್ಮ ಸಮಸ್ತ ದುಃಖ ಶೋಕ ಶಮನ ಮಾಡ್ತದೆ ಧನಧಾನ್ಯ ಪ್ರವರ್ಧನಂ ಧನ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುವ ಸೌಭಾಗ್ಯ ಸಂತತಿಕರಂ ಅಂಜನೆ ಸೌಭಾಗ್ಯ ಅಂದ್ರೆ ಸಾಂಸಾರಿಕ ದಾಂಪತ್ಯ ಜೀವನಗಳು ಸದಾ ಸುಖ ಜೀವನ ಸಂತತಿಕರಂ ಸಂತತಿಲ್ಲ ಸರ್ವತ್ರ ವಿಜಯ ಪ್ರದಂ ಸರ್ವತ್ರ ಮಾತೃತ್ಯಾದ ವಿಜಯ ಪ್ರದಂ ಯಸ್ಮಿನ್ ಮಧ್ಯ ಭಕ್ತಿ ಶ್ರದ್ಧಾ ಸಮನ್ವಿತಃ ಈ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ವ್ರತಮಹಾತ್ಮ ವಿಷಯದ ಕೆನಗಂ ಯಸ್ಮಿನ್ ಕಸ್ಮಿನ್ ಅಂತ ಕೊಟ್ಟು ನನಗೆ ಪಮಲ್ಪಡುವ ಸಂಕಲ್ಪವನ್ನ ಮನಸ್ಸಾವಣಾದಿದ್ದಾನೆ ಈ ವ್ರತನ ಮಕ್ಕಳಿಗೆ ಭಕ್ತಿ ಶ್ರದ್ಧಾ ಸಮನ್ವಿತಃ ಅಂತ ಭಕ್ತಿಪೂರ್ವಕವಾದ ಭಗವಂತನಿಗೆ ಆರಾಧನೆ ಮಾಡುವುದು ನನ್ನ ವಿಶೇಷವಾದ ಯಾವುದೇ ಸತ್ಕರ್ಮ ಮಂತ್ರನಲ್ಲ ಅತಿಶಯವಾದ ಒಂದು ಪುಣ್ಯದ ಭಾಗವಂತಕ್ಕೆ ನನಗ ಪ್ರತಿಭೋಜೆಯ ಮಾಧರ್ಮ ಒಂದು ವಂಚನೆ ಮಾಡಿಕೊಡು ಒಂದು ಅನ್ನದಾನ ಇತ್ಯಾದಿ ಕೂಡ ಮಾಡಿಕೊಡು ಇಹಲೋಕೆ ಸುಖಂ ಮುಕ್ತ ಚಾಂದೇ ಸತ್ಯವರಂ ಇಹಲೋಕೆ ಸುಖಂ ಮುಕ್ತ ಅಂದು ಇದು ಕೂಡ ನಮ್ಮಲ್ಲಿ ಸುಖಂಗಳನ್ನು ಪೂರ ಪಡೆಯುತ್ತೇನೆ ಅದು ಸತ್ಯ ಪೂರ ಮೋಕ್ಷ ಪ್ರಾಪ್ತಿಯಾಗುವುದು ಅಸ್ವಾಮಿ ವ್ರತಮಹಾತ್ಮರು ಇದರಂತೆ ಏರ್ಮಾದ ಈ ವ್ರತ ನಿಯಮನ ಪಾಲನೆ ಮಂತ್ರ ಆಕಾಶಗಳ ಪ್ರಾಣ ದಾರಿದ್ರ್ಯವಂತೆ ಈ ವ್ರತ ಮಂತ್ರಿಯವರ ಆ ಸಮಸ್ತ ದಾರಿದ್ರ್ಯ ದೇವರ ದೂರ ಮಂತ್ರದ ಕೊಡಾನಿಸಿದ ಸಂಪತ್ತು ಪಡೆದು ಕೊನೆಯದಾದ ಆದಿಗ ಮೋಕ್ಷ ಪ್ರಾಪ್ತಿ ಉದಾಹರಣೆ ಐದು ಕನಕುಮಾರಿ ಉದಾಹರಣೆ ಕಲಾವತಿ ಲೀಲಾವತಿ ಸಾಧು ದಂಪತಿ ಅಲ್ಲಿ ಸಂತತಿ ಪ್ರಾಪ್ತಿ ಜಾಣ ಆ ಸಂತತಿ ಪ್ರಾಪ್ತಿ ವ್ರತ ಮಂತ್ರಿ ಅವರ ಸಂತಾನನ ಆ ದೇವರ ಮಂತ್ರದ ಮಾತ ರೀತಿಯಾದ ಸುಖ ಜೀವನ ರೀತಿಯಾದ ಕೊನೆಯದ ಅಂಗಧ್ವಜರಾಜಲ ಈ ವ್ರತ ಮಂತ್ರಿ ಅವರ ಸಮಸ್ತ ರೀತಿಯಾದ ಪಾಲುಗಳು ಕೊಡಾಂಚಿನ ಸುಖ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿ ಪಾದ ಕೊನೆಯಾದ ಮೋಕ್ಷ ಪ್ರಾಪ್ತಿಯ ಉದಾಹರಣೆ ಶಬರಿಕಾದಶಿ ಪುಂಗವರೆಗೂ ಸೋತ ಪ್ರಾಣಿಗರ ನನ್ನ ಭವಿಷ್ಯತ್ತು ವರ್ಪಿಸುತ್ತೆ ಕಲವು ಸರ್ವೇ ಭವಿಷ್ಯಂತೆ ಪಾಪಕರ್ಮ ಪರಾಯಣ ದ್ವಾಪರೆಗಂತಿಯಾದ ನನ್ನ ಪುಣ್ಯ ಕಲಿಯುಗದ ಮನುಷ್ಯರ ಮಾತ್ರ ಪಾಪಕರ್ಮ ಎಲ್ಲವರ ಅನೇಕ ರೀತಿಯಾದ ಮನುಷ್ಯ ಪಾಪಕರ್ಮ ಅವರ ಕ್ಲೇಶಪುಂಡ ನಾನಾ ರೀತಿಯಾದ ದುಃಖ ನಾನಾ ಪೀಡ ಪ್ರಪೀಡಿತ ಆನಂದವಾಂತಿತೆ ಪೀಡ ಮನುಷ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುವುದು ನಿರ್ಧನಾಶ್ಚ ಭವಿಷ್ಯಂತೆ ಧನ ಸಂಪತ್ತು ಪೂರದಿಂದ ಅನೇಕ ರೀತಿಯಾದ ಮನುಷ್ಯಗೆ ದುಃಖದ ಜೀವನ ಪ್ರಾಪ್ತಿಯಾಗುವುದು ಕಲೆ ಅಲ್ಪಾಯುಷ್ಯಸ್ತದ ಬಂತುರೆ ಕಲಿದ ಮನುಷ್ಯರು ಮಾತ್ರಲ್ಲ ಅಲ್ಪಾಯುಷ್ಯದ ಜನಕ ಸಮಸ್ತ ಮನುಷ್ಯನೇ ದುಃಖ ದೂರ ಓಡಾಡ ಯಾವ ವೃತನೆಯನ್ನು ಪಾಲನೆಯಿಂದ ಕಲಿಯುವರು ಬೇಗ ಫಲಪ್ರಾಪ್ತಿ ಅಂಚುತ್ತೆ ಸ್ವಲ್ಪ ಶ್ರಮ ಇವಂತ ಶ್ರಮವಂತದ್ದು ಅಲ್ಪಚಿತ್ತ ಉಂಟ ಮನಸ್ಸದೇದು ಅಲ್ಪಕಾಲೇಶ್ಚ ಅಂತ ಸಮಯಗಳು ಯಾವ ವ್ರತಮಂತಿಲ್ಲ ಮಹತ್ ಪುಣ್ಯ ಪ್ರಾಪ್ತಿಯ ವ್ರತವನ್ನೇ ಪಡೆದು ಆ ಶ್ರವಣಕಾದಶ ಪುಂಗವೆರಡ ತ್ರಿಕಾಲ ಜ್ಞಾನಿಯಾಂಚಕ್ಕೆ ಸೂತ ಪ್ರಾಣಿಗರ ಕೆಲವರ ಕನಕ ಆ ಸೂತ ಪ್ರಾಣಿಗರ ಪ್ರಥಮದ ನಾರದರು ಶ್ರೀಮನ್ನಾರಾಯಣ ದೇವರು ವೈಕುಂಠ ಲೋಕಡೆ ಬಂದಿನ ನಾರಾಯಣ ದೇವರು ಮುಖಾಂತರವಾದ ಬಂದಿನ ಈ ಸತ್ಯನಾರಾಯಣ ಮಹಾತ್ಮದ ಕಥೆಯ ಪುರ ಸೇರಿದ್ರೆ ಋಷಿಪುಂಗವರ ಗೊತ್ತರಿವಾದ ಗುರುಪುರ ಅಂದಿನ ಪುಣ್ಯ ಕಥೆನ ಈ ದಿನ ಸಂಸಾರ ಬಂಧುವರ್ಗ ಸಪರಿವಾರ ಸರ್ವತ್ರ ಕೂಡ ಒಂದು ಸೋಮನಾಥ ದೇವರ ಪುಣ್ಯ
ಕ್ಷೇತ್ರಗಳು ಬಂತು ಯಥಾಶಕ್ತಿ ಕಲಶಮತ್ಯುಡು ಮಂದಿ ಜೊತೆ ಆರಾಧನೆನ ಆ ಲಕ್ಷ್ಮೀಪತಿ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ತದೇಕ ಸನ್ನಿಧಾನ ಸ್ವೀಕಾರವಂತಂದು ಯಜಮಾನರಿಗೆಲ್ಲ ಏನ ಧರ್ಮಪತ್ನಿ ಏನ ಸುಪುತ್ರಿಗಳ ಜನ್ಮದಾತಿ ಜನನಿ ಸಂಸಾರ ಪರಿವಾರ ಬಂಧುವರಿಗೆ ಮಾತ್ರಿಗಳ ದೇವರ ಆಯುರಾರೋಗ್ಯಾನಂದೇಶ್ವರ ಧರ್ಮಂತದಂ ಅಂಜನ ಭವಿಷ್ಯತ್ತಿಗೆ ನಾನಾ ಇತ್ಯಾದಿಗಳ ಪಾಲುವರ್ತಿ ಮಾತು ಕಷ್ಟ ದುಃಖ ತಾಪತ್ರೆ ಪೂರ ದೂರ ಬಂದ್ಪಡ ಮನಸ್ಸದ ಮಾತು ಸಂಕಲ್ಪ ಪೂರ ಕಾಲ ಕಾಲಗಳ ಧರ್ಮಂತದ ವರ್ತಮಾನ ಕಾಲದ ಗ್ರಹದೋಷುಟ್ಟಾದ ಸಮಸ್ತ ಅರಿಷ್ಟನ ಮಾತ ದೂರ ಮಲ್ಪಂಜಿನ ಮಾದ ಕೆಲಸ ಕಾರ್ಯ ವಿಜಯಪ್ರದ ಕೈಕಾಲ ದೇಹವು ಶರೀರವು ಮಾತೃತಿಯಾದ ಸೌಖ್ಯ ಮಾನಸಿಕ ಆರೋಗ್ಯ ನೆಮ್ಮದಿ ಶಾಂತಿಯನ್ನ ದಶದಿಕ್ಕಲ ಮಾನ ದೋಷ ದೂರ ಮಾಡ್ತಿದ್ದು ಉತ್ತರೋತ್ತರವಾನ್ ಶಿವ ಅಭಿವೃದ್ಧಿಯನ್ನ ಆ ಭಗವಂತನಲ್ಲಿ ಪರಿಪೂರ್ಣ ವಾಂಚತೆ ಅನುಗ್ರಹ ಸಂಸಾರದ ಪಾಲಕ ಸದಾಕಾಲ ಶ್ರೀರಕ್ಷೆಯಾದ ಕಾಪಾಡುತ್ತಿದ್ದದ್ದು ಇನ್ನೇ ದಿನ ತಿಸಿಂದ್ಯ ಯಥಾಶಕ್ತಿ ಆ ಕಲಶಮಧ್ಯಳು ಆ ಲಕ್ಷ್ಮೀ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ಆರಾಧನೆಯಿಂದ ಜನ ಪೂಜಾ ಕಲ್ಪೋಕ್ತವರಂತಿನ ಮಾತ ಶುಭಬಲ ಸಂಸಾರದ ಪಾಲ ಪ್ರಾಪ್ತಿನ ಅಂತೇಳಿ ಸುಪುತ್ರಿನ ಜನಮನಸ್ಸದ ಸಂಕಲ್ಪಗೊಂಡ ಅಲ್ಲ ಮನೋಕಾಮನೆಯನ್ನು ಇಷ್ಟಾತ್ಮನಂತದ್ದು ಮಾತರಿಕೆಯಾದ ಸಂಸಾರದ ಐಕ್ಯಮತ್ಯ ಸಹಬಾಳ್ವೆ ಸಾಮರಸ್ಯ ಪ್ರೀತಿ ವಾತ್ಸಲ್ಯದ ಒಂದು ನಿರಂತರವಾದ ನಿತ್ಯದ ಅನುದಿನದ ಮಂಗಳಕರ ಕ್ಷೇಮಕರ ಆನಂದಮಯ ಸಂತೋಷದ ಜೀವನ ಲಕ್ಷ್ಮೀ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ನಿಗಲ ಪಾಲುದಾದ ಕುರಿತು ಯಜಮಾನರಿಟ್ಟ ದೀರ್ಘ ಆಯುಷ್ಯ ಪ್ರಾಪ್ತಿಯಾವಡ ನಾರಾಯಣ ದೇವರ ದೀರ್ಘ ಆಯುಷ್ಯನ ಕುರಿತು ಏನ ಧರ್ಮಪತ್ನಿಗೆ ದೀರ್ಘ ಸೌಮಾಂಗಲ್ಯ ಭಾಗ್ಯನು ದೀರ್ಘಕಾಲನ ಹಣೆಯ ಪವಿತ್ರವಾದ ಕುಂಕುಮ ತಾಳಿದ ಭಾಗ್ಯನು ಜಗಜ್ಜನನಿಯ ಅಂಚತ್ತಿ ನಾರಾಯಣ ದೇವರನ್ನ ಸದಾಕಾಲ ಪಾದ ಸೇರುವಂತೆ ಚಿತ್ತಿ ಆ ಲಕ್ಷ್ಮೀ ದೇವಿ ಧರ್ಮಪತ್ನಿ ದೀರ್ಘ ಸೌಮಾಂಗಲ್ಯ ಪ್ರಾಪ್ತಿ ಮನ್ಪಾದ ಹೊರಡ ಅಂಚನೆ ಏನ ಜನನಿ ಆ ಮಗಳ ನಡೆ ಸುಖ ಆರೋಗ್ಯ ದೀರ್ಘಾಯುಷ್ಯ ದೀರ್ಘಕಾಲ ಆ ಜನನಿನ ಪಾದ ಸೇವೆ ಮತ್ತು ಸೌಭಾಗ್ಯಲ್ಲ ಇದರ ಪಾಲದ ಆ ದೇವರ ಒಂದು ಕೊನೆಯದಾದ ನಾರಾಯಣ ದೇವರ ಸನ್ನಿಧಾನಕ್ಕಂದು ಅಂಜನ ವಿಶೇಷವಾದ ಯಥಾಶಕ್ತಿ ಭಕ್ತಿಯ ಕೊರತಿಂಚಂತೆ ಆ ಅನ್ನದಾನದ ಫಲಸ್ವರೂಪಂಚುಂಡ ಮಾ ಶುಭ ಫಲ ಪ್ರಾಪ್ತಿ ಕೊನೆಯದಾದ ಅಪರಮಾತ್ಮಡ ಭಕ್ತಿಯ ಮಾತ್ರ ಪ್ರಾರ್ಥನೆ ಶ್ರೀಲಕ್ಷ್ಮೀ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿನೇ ನಮಃ मनसो दुष्टप्रार्थनां समर्थयामि मङ्गलं भगवान् विष्णोर् मङ्गलं मधुसूदनः मङ्गलं देवकी पुत्रो मङ्गलाय तनो हरिः श्रीलक्ष्मी सत्यनारायण देवर पादारविन्दಕ್ಕೆ गोविन्दारि गोविन्द अन्यथा शरणास्ते त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष पुरुषोत्तमा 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 श्रीलक्ष्मी सत्यनारायण स्वामिने नमः प्रार्थनां समर्पयामि परमपूजां समर्पयामि पूजां वदामि नारायणाय विद्महे वासुदेवाय नमः नारायणाय ओम नारायणाय विद्महे वासुदेवाय महालक्ष्मी विद्महे विष्णु लक्ष्मी सत्यनारायण कल्पोजाराधने भगवान मांगल्यमूर्ति श्री लक्ष्मी सत्यनारायण दिव्यनारायण प्रियनारायण कृष्णार्पणमस्तु सर्वं कृष्णार्पणमस्तु अच्युतानंदानं हरान राम शिवान हरान शिवाय नमः प्रसीद ओम गणपति ब्रह्मार्पणम् ओम ब्रह्मार्पणं ब्रह्महविर् ब्रह्मात्मनामं ब्रह्मैव देवगन्तव्यं ब्रह्मकर्मदमादिना कायेन वादनस्यन्तिरध्यात्मना वर्तते शिवनारायणाय समर्पयामि यजमानस्य पूर्वाभाद्रनक्षत्रराशेन सुधाकरात्नालये यजमानसः कुटुम्ब सपरिवारस्य समस्तमङ्गलाप्राप्त्यर्थं श्री लक्ष्मी सत्यनारायण देवता अनुग्रह प्रसाद मध्याह्नकाले लक्ष्मी सत्यनारायण कल्पोत्तरपूजाराधने भगवान् मांगल्यमूर्ति श्री लक्ष्मी सत्यनारायण देवता तत्सर्वं ब्रह्मार्पणम् ध्यान देवनादर्वे
सुदहं पौत्रश्चन्द्रविभूषणशय्यावनहं ब्रह्माणं वरमन्दिरं सुरगणाजस्य प्रभो सेवकाहं सत्रैलोक्यकुटुम्बबालर्यार्थये ब्रह्मावाल्गिरीशेषगरुडा देवेन्द्रकामगुरुं चन्द्रार्कवरुणालोमनजमत्तेर्विघ्नेश्वरं नासत्यन्दलवनप्रणजां सस्त्रीकास्तुङ्गवाहटजनं कुर्वन्तु मङ्गलम् गंगा सिंधु सरस्वती यमुना गोदावरी नर्मदा कृष्णा देवरदे बलिवदयो श्रीगण्डकी गोमतीं कावेरी कपिला प्रयागवनदा नेत्रावलित्यादयो नत्यश्रीहरिवादं निर्ववर्तन्तो मङ्गलम् आदित्यादि नवग्रहा शिवगिरामीशादयो राशयो नक्षत्राणि संयोगकास्तदयस्तद्देवता सुप्राणम् आसाभ्यारतवस्तदैव दिवसा सूर्यास्तदारात्रयः सर्वे स्थावरजिङ्गमहं तदेवं मङ्गलम् परिष्टानि पश्यन्ते दुरितानि भयानि च शान्तिरस्तुरवं जास्तु गृहात् कुर्वन्तु मङ्गलम् ॐ शान्तिः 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 अमृताभिषेको अस्तु यस्मै त्वं सूर्यदेजातवेदमलोकमग्नेर्नमस्योरम् अश्विनं सुपुत्रं वीरवन्दकं कौन्दं षदे स्वस्तिं श्रीमद्विस्पवायुष्यवारोग्यमाविधारोजं क्षोभान् महीयदिं धान्यं धनं पुषं बहुकीर्तिलाभं शतसंवत्सरं
Thank you.